कटाक्षे हरिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामये। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीरे तस्मिन् दुरात्मनि सुरारिबले च दिव्या तं तुष्टुप्रणतिनम्रशिरोधरांसा वाग्भिः प्रहर्षपुलकोदगमचारुदेहा देव्यायया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतः विदधातु शुभानिशानः यस्याः प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिका किल जगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्रीः स्वयं सुदिनां भवने स्वलक्ष्मीः पापात्मनां कृतधियां हृदये सुबुद्धिः श्रद्धा सदां कुलजनप्रभवस्य लज्जा तां त्वां नताः परिपालय देवि विश्वम् किं वर्णयामचिन्त्यमेतत् किं चादिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु दिव्यसुरदेवगणाधिकेषु हेतु समस्तजगतां त्रिगुणापि दोषैः न ज्ञायसे हरिहरादिविरक्त्यपार सर्वाश्रयाखिलमिदं जगदंशभूत मया कृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतुर्रुचार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतद्वसारे मोक्षादिविमुनिभिरसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिकासु विमलयुष्मां निधान मुद्गीतरण्यपदपाठवतां च साम्ना देवी त्रयी भगवते भवभावनाय वार्तात् सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीः कैटवारि हृदये कथिताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अद्याद्भुतं प्रहृतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटे करालमुद्यच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रम्
कैजीव्यते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवते भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेत नीतं बलं सुविपुलं महिषासुरस्य तेषां मता जनपदे सुधनानि तेषां यशांसि न च सेदति धर्मवर्गः धन्यास एव निभृतात्मजभृत्यदारा येषां सदा हृदयदा भवति प्रसन्ना धन्यानि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृते करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रये विफलदा ननु देवि तेन दुर्गे स्मृता हर्षिभीतिमशेष जन्तो स्वस्तैः स्मृता मतिमतेव शुभां ददासि दारिद्र्य दुःख भयहारिणि कालवदन्या सर्वोपकारकरणाय सदा चित्ता एविर्हते जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् संग्राम मृत्युमधिगम्य दिवं प्रयान्तु महितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरान् यात् प्रहिणोषि शस्त्रम् लोकान् प्रयान्ति रिपुभोऽपि हि सहस्रभूता इत्थं मतिर्भवति ते स्वपितेति साध्वी खड्गप्रभानि करमे स्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन ऋषोऽसुराणां यन्नागता विलयं सुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तदेतदविचिन्त्यमतुल्यमन्ये वीर्यं च हन्त्रि तदेव पराक्रमाणां दैवीश्वरि प्रकटितैव दया त्वेथं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिपुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देववरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन रातं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमाप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके गरुडाश्वरेण न पाहि चापद्यानि स्वरेण च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति यानि चार्थघोराणि तैरक्ष्मास्तथा